समर्पयामि। ओम अपोष्टामये भूवाताने चेतनातनः महेरणाय चक्षते यो शिवतमो रसः तस्य भाजाय कुसरेतो मातः तस्मात् तरङ्गमो वा यच्चक्य मांगल्य ज्योतोभ्यो नमः शुद्धोदक स्नानं समर्पयामि। ओम ओम मांगल्य ज्योतोभ्यो नमः कुंकुम हरिद्रां समर्पयामि। कुंकुमं शोभनं दिव्यम् अलङ्कारार्थं शोभनार्थं कुंकुमं धारयामि। कुंकुम कुंकुमं अक्षतान् धवलान् धारयामि। कुंकुमान् नमो मङ्गलज्योतिभ्यो नमः अक्षतान् समर्पयामि। आयने देवरायने दुर्वाधवन्दुष्टिने अष्टात्रापन्ददेशनमः। ओम माङ्गल्यज्योतिभ्यो नमः पुष्पान् समर्पयामि। ओम हिरण्यवर्णां हरिणीं सुवर्ण हिरण्यवर्णां हरिणीं सुवर्णरजस्फुटां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो 2 పేరు వరవాలి।